ॐ श्रीगणेशाय नमः। मूलाकरान्तमोदकं सदा विमुक्तिसाधकं कलाधरवतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते वदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरमितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् मचिन्त्य रूपमन्तहीनमन्तराय कृन्तनम् हृदयन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽन्वः प्रयागति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमद्युपैति सोचिरा।